विशांपदे जयध्वजस्य पुत्रस्तु तालजंग महाबला तस्य पुत्रसतान्नेव तालजंग इति श्रुतः तेत्वा दर्शनो भवेत् योषो बहुशास्त्रेण जगत कठिन त्वयाः भातिरश्मि सहस्रेण शारदेनैव भास्करः एष नागमनुशेषो महिष्मत्यां महाद्युतिः कर्कोटकसुतं जित्वा पुर्यं तत्र निवेशयत रुद्रशून्यप्रतापमान वाराणस्यमभूद्राजा कैतम्पुरमेव तु रुद्रश्रेणस्य पुत्रभूत दुर्दमो नाम पार्थिवः दुर्दमस्य सुतो धीमन् कनको नाम वीर्यवान् कनकस्य तदायादशचत्वारो लोकविश्रुतः कृतवीर्यः कृताग्निश्च कृतवर्मा तथैव च कृतोदश चतुर्थो भूत् कृतवीर्यः चतुस्सूर्जुनः जातकर सहस्रेण सप्तदीपेश्वरो नृपः वर्षायुतं तपस्ते दुश्चरं पृथिवी